शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारंभं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुदेवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। इदानीं समास प्रकरणे समासवर्गे वयम् अस्माकं गतवर्गे बहुव्रीहि समास विषये चर्चाम् आरब्धवन्तः। तत्र अहं पश्यामि एकक्षणम् अहं किञ्चित् स्क्रीन् शेर् करिष्यामि। एतावत्पर्यन्तं वयं चर्चां कृतवन्तः। यदा एकक्षणं बहुव्रीहिसमासस्य यदा आरम्भं कृतवन्तः तत्र द्विधा तस्य विभागः इति मया प्रतिपादितः। तत्र सामान्य बहुव्रीहिसमासस्य विषये किञ्चित् विवरणमपि कृतवान्। द्वितीयार्थबहुव्रीहिः अनन्तरं तृतीयार्थबहुव्रीहिः चतुर्थ्यर्थबहुव्रीहिः तस्य विषये किञ्चित् विवरणमपि मया प्रतिपादितं। भवन्तः स्मरन्ति यदा पश्यतु समास अधिक समानाधिकरण बहुव्रीहिरेव सामान्यशब्देन अत्र व्यवहृतः। अनन्तरं षट्सु अपि भेदेषु विग्रहे पदद्वयमपि प्रथमाविभक्त्यन्तं भवति। एतदपि मया उक्तम्। किन्तु अन्यपदार्थस्य बोधकं यत् इति पदं यत् इति तत्र उच्यते यादृशविभक्त्यन्तं भवति तद्विभक्त्यर्थनाम्ना व्यवहारः भवति। अहं तद् किञ्चित् एतत् पूर्वतन स्लैड् दर्शयामि एकक्षणम्। एतदेव तत्र तस्य आशयः पश्यतु। तत्र प्राप्तम् उदकं यः सः इति तत्र यः यं सः इति यम् इति अस्ति। तेन कारणेन एतद् द्वितीयार्थबहुव्रीहिः इत्युच्यते। पीतं क्षीरं येन सह इति यत् इत्यस्य तृतीय एकवचनम् अत्र अस्ति। पीतं क्षीरं येन सह इति तस्मात् अत्र तृतीयार्थबहुव्रीहिः येन इति। तदनुसारं यदा दत्तः पशुः यस्मै इति तत्र किं भवति चतुर्थी भवति। तस्मात् चतुर्थ्यर्थबहुव्रीहिः इत्युच्यते। उद्धृतं जलं यस्मात् इति यस्मात् इति पञ्चमी तस्मात् पञ्चम्यर्थबहुव्रीहिः इति। पीतम् अम्बरं यस्य सः इति षष्ठी यस्य षष्ट्यर्थबहुव्रीहिः। बहूनि फलानि यस्मिन् सः इति यस्मिन् इति सप्तमी तस्मात् सप्तम्यर्थबहुव्रीहिः इति। एवं तस्य गणना एवं तस्य व्यवहारः भवति लोके। तदेव अत्र एतेन वाक्येन उक्तं। किन्तु अन्यपदार्थस्य बोधकं यत् इति पदं तत्र विग्रहे यादृशविभक्त्यन्तं भवति तद्विभक्त्यर्थनाम्ना व्यवहारः इति उक्तम्। एतत् वयं जानीमः। एतत् गतवर्गे मया प्रतिपादितम् एतत्। कारणम् अन्यपदार्थबोधकमस्ति तत्र यत् इति अस्ति। अन्यसमासानां तत्र विग्रहवाक्ये यत् इति न दृश्यते। तत् केवलं बहुव्रीहिसमासे एव भवति। तद् यत् इति योजनेन अन्येषाम् अन्ययोः पदयोः अर्थस्य गौणता भवति। मुख्यार्थः कश्चन भिन्नः भवति। तत्र गौणत्वं प्राप्नोति। तस्मादेव बहुव्रीहिसमासे वयं किं वदामः बहुव्रीहिसमासः उपसर्जनम् इति वदामः। तदपि एक टेक्निकल टर्म् अस्ति उपसर्जनम्। उपसर्जनं नाम गौणः इत्यर्थः। मुख्यार्थः नास्ति तत्र गौणार्थः भवति। यथा पीतम् अम्बरं यस्य सः एतद् विवृतं मया इदानीं। पीतम् अम्बरश्चेति विग्रहे पदद्वयमपि प्रथमान्तम्। अन्यपदार्थस्य बोधकं यत् इति पदं तत्र षष्ट्यन्तं पश्यतु। यस्य सः इति षष्ट्यन्तमस्ति अत्र। पीतम् अम्बरं यस्य सः इति यत्पदं षष्ट्यन्तम्। अतः अयं
षष्ट्यर्थ बहुव्रीहिः इत्युच्यते इति अस्ति। एवम् अन्येषां सामान्य बहुव्रीहि विषये अस्माभिः ज्ञातव्यम् इत्यर्थः। एतावत्पर्यन्तं बहुपद बहुव्रीहिः सामान्ये एव अन्तर्भवति, विशेषनियमः। तद् यदा भवति तदा वयं पश्यामः। तावदेव तत्र विवरणमस्ति तस्य। तदनन्तरं पुनः वयम् अग्रे गच्छामः। इदानीम् अस्माकं विषयः अस्ति विशेषार्थ बहुव्रीहि इति विषयः। तत्र वयम् एकैकं पश्यामः। विशेषार्थः विशेषः नवधा इति पूर्वमेव प्रतिपादितम् अस्माभिः। व्यतिकरणः, तत्र संख्योत्तरपदः, संख्यो उभयपदः, सह पूर्वपदः, व्यतिहारलक्षणः, दिगन्तराळलक्षणः, नै बहुव्रीहिः, प्रातिबहुव्रीहिः, उपमानपूर्वपद इति तत्र भेदाः भवन्ति। तत्र एतत् सर्वं तस्य उदाहरणानि सन्ति। तत्र यदा व्यतिकरण चक्रं पाणौ यस्य सः चक्रपाणिः इति वयम् एतत् किञ्चित् अपर सोर्स्तः वयं पश्यामः। एतत् केवलं भवतां पुरतः एवम् उदाहरणाय मया दर्शितः। संख्योत्तरपदः इति विंशतेः समीपे ये सन्ति इति तत्र उपविंशः इति अस्ति। तत्र संख्या उत्तरपदे अस्ति। संख्यो उभयपदः इति अस्ति। सः पूर्वपदः अस्ति। वयं तत्र किञ्चित् सोर्स् भिन्नं पश्यामः। इतः पश्यामः। व्यतिकरणबहुव्रीहिः इति अस्ति। तत्र व्यतिकरणबहुव्रीहिः इति प्रथममस्ति। तद्वयं पश्यामः। तत्र एकक्षणं पश्यतु। व्यतिकरणबहुव्रीहेः कानिचन उदाहरणानि तत्र अन्यानि दत्तानि सन्ति। पश्यतु। व्यतिकरणम् इत्युक्ते किमस्ति? वयं पूर्वं दृष्टवन्तः समानाधिकरणम् इति। राइट? समानाधिकरणम् इति। समानाधिकरणम् इत्युक्ते तत्र विभक्ति समाना भवति, प्रथमा विभक्ति भवति सर्वत्र। यदा पीतम् अम्बरं यस्य सः इति। अन्यथा किं दृष्टवन्तः वयं? तत्र पश्यतु एकक्षणम्। अत्र पश्यतु। अत्र सर्वत्र समान विभक्ति अस्ति। प्रथमं प्राप्तम् उदकं, पीतं क्षीरं, दत्तः पशुः, उद्धृतं जलं, पीतम् अम्बरं, बहूनि फलानि। एतेषु सर्वेषु उदाहरणेषु पदद्वयमपि समानविभक्तिकम् अस्ति। तस्मादेव समानाधिकरणम् इत्युच्यते। यदि तद् विपरीतं भवति, एकं पदम् एकविभक्ति, अपरं पदम् अपरविभक्ति भवति, तर्हि व्यतिकरणम् इत्युच्यते। अधिकरणं समानं नास्ति। अधिकरणं भिन्नं भिन्नं भवति। अधिकरणं भिन्नम् इत्युक्ते विभक्ति भिन्ना भवति। तस्मात् एतस्य व्यतिकरणबहुव्रीहिः इत्युच्यते। अस्मिन् उदाहरणे भवन्तः तद् द्रष्टुं शक्नुवन्ति। तत्र पश्यतु। चक्रं पाणौ यस्य सः। चक्रम् इति प्रथमा, अनन्तरं पाणौ इति तत्र द्विवचनं, तदपि सप्तमी द्विवचनं। तर्हि तत्र चक्रं पाणौ इति प्रथमम् एकमस्ति, तदेव अत्र प्रतिपादयति। तत्र पश्यतु। चक्रपाणिः कृष्णः युद्धे शिशुपालं व्यापादयत् इति वाक्यम्। चक्रपाणिः कृष्णः। चक्रपाणिः इति बहुव्रीहिसमासः। तत्र किमस्ति? चक्रं पाणौ यस्य सः इति चक्रपाणिः कृष्णः इत्यर्थः। अस्मिन् वाक्ये चक्रम् इति विभक्ति भिन्ना, पाणौ इति विभक्ति भिन्ना। तस्मादेव व्यतिकरण बहुव्रीहि इत्युच्यते एतस्य। भालचन्द्रः गणपतिः अस्माकं भवतापं हरतु इति एकं वाक्यं। किमस्ति? चन्द्रः भाले यस्य सः। चन्द्रः भाले यस्य सः इति अत्रापि एवमेव अस्ति। चन्द्रः इति तत्र प्रथमा एकवचनं, भाले इति सप्तमी एकवचनं। तर्हि अत्रापि समानाधिकरणं नास्ति, व्यतिकरणम् अस्ति। इत्युक्ते तत्र एकं प्रथमा एकवचनम्, अपरं सप्तमी, समानविभक्तिकत्वं नास्ति। तस्मात् एतत् तत्र चन्द्रमौलिः शिवः त्रीणि पुराणि निर्दग्धवान्
इति एकं वाक्यं। तस्मिन् वाक्ये पश्यतु, चन्द्रमौलिः इति अस्ति। चन्द्रमौलिः इति तस्य विग्रहं कथमस्ति? चन्द्रः मौलौ यस्य सः इति चन्द्रमौलिः शिवः, शिवपर्यायः। तत्रापि एवमेव भवन्तः द्रष्टुं शक्नुवन्ति। चन्द्रः इति प्रथमा एकवचनं, मौलौ इति सप्तमी एकवचनं। तर्हि अत्रापि समानाधिकरणत्वं नास्ति, व्यतिकरणत्वम् अस्ति। विषकण्ठः शिवः अस्माकं विषसमानान् कामादीन् शत्रून् नाशयतु इति एकं वाक्यं। विषकण्ठः इति अस्ति। विषं कण्ठे यस्य सः, विषं कण्ठे यस्य सः इति विषकण्ठः। अत्रापि समान एव विषयः। तत्र विषं कण्ठे इति अस्ति। तत्र प्रथमशब्दः भिन्नः, द्वितीयशब्दः भिन्नः। एवं तत्र भिन्नप्रयोगः भवति, अर्थात् भिन्न अधिकरणं भवति इत्यर्थः। तर्हि एवं यत्र समानविभक्तिकत्वं नास्ति तत्र किं भवति? तत्र व्यधिकरण बहुव्रीहि इति तदुच्यते। एवं व्यधिकरण बहुव्रीहि इत्यस्य कानिचन उदाहरणानि अत्र दर्शितानि। केचन नियमाः सन्ति, तदनन्तरं वयं पश्यामः। इदानीं सामान्यपरिचयः अत्र विषयः, अग्रे वयं गच्छामः। इदानीं व्यधिकरण बहुव्रीहि कथनानन्तरं तत्र वयम् अग्रिममस्ति संख्योत्तरपदः इति द्वितीयः विशेषसमासः, विशेषबहुव्रीहि। तत्र अस्ति, तत्र पश्यतु, संख्य उत्तरपदमस्ति। शब्दादेव वयम् अवगन्तुं शक्नुमः, उत्तरपदत्वं संख्या। तत्र समासे पदद्वयं, तत्र उत्तरपदं संख्या भवति, उत्तरपदं तत्र संख्या भवति इति संख्योत्तरपदः इति। ग्रामे अस्मिन् उपदशानि गृहाणि सन्ति इति एकं वाक्यं। ग्रामे अस्मिन् उपदशानि इति एकं वाक्यं। तत्र उपदशानि इति तत्र शब्दशः अर्थः न भवति, दशानां समीपे। तत्र अस्पष्टता अस्ति, दश अस्ति वा न वा इति न, परन्तु दशदा नवापि भवितुमर्हति, अष्टापि भवितुमर्हति। तत्र तादृशम् अर्थं बोधयति। अत्र दशानां समीपे यानि सन्ति तानि उपदशानि, दशानां समीपे यानि सन्ति तानि उपदशानि इति एकं विग्रहवाक्यम्। अपरं पश्यतु, अस्यां कक्षायाम् अत्र वैशिष्ट्यं नाम किमस्ति? अत्र उपदश उत्तरपदं संख्या अस्ति, उत्तरपदं संख्या अस्ति। अनन्तरम् अस्यां कक्षायाम् आसन्नविंशाः छात्राः पठन्ति, आसन्नविंशाः छात्राः पठन्ति। विंशतेः ये आसन्नाः ते आसन्नविंशाः इति तत्र आशयः। समीपमित्येव अर्थः, तत्रापि समानमेव, अर्थे अधिकभेदः नास्ति। उप इत्येव अर्थेपि आसन्नविंशः इति समीपं, विंशतेः समीपम् इत्यर्थः। भारतदेशे अदूरत्रिंशानि राज्यानि सन्ति, अर्थात् तत्र अधिकदूरं नास्ति। त्रिंशतः यानि अदूराणि तानि, अर्थात् समानार्थः उपत्रिंशत् इत्यर्थः। वसन्ते फलिते अस्मिन् आम्रवृक्षे अधिकसहस्राणि फलानि सन्ति इति। तत्र किमस्ति? सहस्रात् अधिकानि इत्यर्थः। अर्थात् आम्रवृक्षः तस्मिन् सहस्रात् अधिकानि इत्यर्थे अधिकसहस्राणि इति प्रयोगः भवति। तर्हि एवम् अत्र सर्वत्र वैशिष्ट्यं नाम समासः बहुव्रीहिः अस्ति। वैशिष्ट्यं बहुव्रीहेः अत्र विशेष बहुव्रीहि समासः, तत्र विशेषतया संख्योत्तरपदः इति। अत्र सर्वत्र एतादृश शब्दाः यदा पुनः भवता दृष्टिपदम् आगच्छन्ति चेत् तदा भवता अवगन्तव्यम् इत्यर्थः। पश्यामः, अत्र एतस्य किञ्चित् विवरणं पश्यामः वयं। तत्र किञ्चित् यत्र विशेषविवरणमस्ति तदपि पश्यामः। पूर्वपदं कथं भवति एतस्य?
अव्ययं भवति अथवा आसन्न अदूर अधिक इत्यादि। उत्तरपदं संख्यावाचकं पदं भवति। उदाहरणानि तत्र दत्तानि उपदशाः आसन्नविंशाः अदूरत्रिंशाः अनन्तरम् अधिकसहस्राणि इत्यादीनि उदाहरणानि। विग्रहवाक्यं दशानां समीपे ये सन्ति भवन्तः अपि पठितुं शक्नुवन्ति। मैक् भवन्तः आन् कर्तुं शक्नुवन्ति। विंशतेः ये आसन्नाः ते, अनन्तरं त्रिंशतः ये अदूराः ते, अनन्तरं सहस्रात् अधिकाः। तत्र अन्ये विशेषाः समस्तपदस्य लिङ्गं विशेष्यानुसारेण तत्र भवति इति अस्ति। अर्थात् पदं भवति, समासः भवति। समासः यदा भवति समासोत्तरं तस्य शब्दस्य पदस्य लिङ्गं किं स्यात्, तत् पुल्लिङ्गे भवति वा स्त्रीलिङ्गे भवति वा नपुंसकलिङ्गे भवति वा इति। सामान्यतः अत्र सर्वत्र कथं भवति, यद् विशेष्यं भवति तस्य अनुसारं, कारणं सामान्यतः बहुव्रीहिसमासः विशेषणं भवति खलु। सामान्यतः यदा पूर्वमपि वयं दृष्टवन्तः चक्रपाणिः, चक्रपाणिः इति शिवः इति पुल्लिङ्गे अस्ति, तस्मात् चक्रपाणिः इति स्त्रीलिङ्गे भवति, पुल्लिङ्गे भवति। एवं विशेष्यं यदस्ति तस्य आधारेण भवति। अत्रापि पश्यतु, अत्र उदाहरणे यदा उपदशाः दशानां समीपे ये सन्ति इति पुल्लिङ्गे अस्ति, तर्हि उपदशाः इति पुल्लिङ्गं भवति। यदा विंशतेः ये आसन्नाः ते इति पुल्लिङ्गे अस्ति, तस्मात् आसन्नविंशाः भवन्ति। तर्हि विशेष्यं यदस्ति विशेष्यानुसारं पश्यतु। अत्र प्रथम उदाहरणे गृहाणि इति विशेष्यं नपुंसकलिङ्गमस्ति, विशेष्यं नपुंसकलिङ्गमस्ति, तर्हि अत्र पदमपि नपुंसकलिङ्गं। द्वितीय उदाहरणे छात्राः इति विशेष्यं, तर्हि तत्र आसन्नविंशाः इति पुल्लिङ्गे। तृतीय उदाहरणे राज्यानि इति नपुंसकलिङ्गे, नपुंसकलिङ्गं बहुवचनं, तर्हि अदूरत्रिंशानि। चतुर्थम उदाहरणे फलानि नपुंसकलिङ्गं, तस्मात् अधिकसहस्राणि इति नपुंसकलिङ्गं। तर्हि अत्र समासे अत्र विशेषतया अत्र वैशिष्ट्यं नाम तत्र विशेष्यस्य लिङ्गानुसारं किं भवति, समस्तपदस्यापि लिङ्गनिर्णयः भवति इत्यर्थः। तत्र विशेषनियमाः तत्र अस्मिन् विषये किञ्चित् पश्यतु। तत्र पश्यतु, अव्ययानाम् आसन्न अदूर अधिक इत्येतेषां शब्दानां संख्यावाचिनां च शब्दानां संख्यावाचिना शब्देन सह समासः भवति। विशेषनियमः एतस्मिन्नपि समासे अन्यपदार्थः प्रधानं भवति। उप इत्यव्ययं समीपार्थे वर्तते, एवमेव आसन्न अदूर इति च शब्दौ अपि समीपार्थे वर्तते। तदेव अहं पूर्वम् उक्तवान्, तत्र समीपार्थे भवति इति आसन्न दूरम् इत्यादिकं तत्र आगतं, तत्सर्वं समीपार्थमेव तत्र बोधयति उप इत्यस्य इव। उपदशाः इत्यादिषु उदाहरणेषु दशन् इत्यादीनि उत्तरपदानां प्रातिपदिकस्वरूपाणि, किन्तु समासे कृते तेषाम् उपदशाः इत्यादीनि आकारान्तरूपाणि भवन्ति। तत्र कस्य किं रूपान्तरं भवति इति पश्यत। तत्र किञ्चित् एकम् इतोपि तत्र दर्शयति, वयं पश्यामः। मूलतः तस्य भिन्न प्रातिपदिकस्वरूपं भवति। प्रातिपदिकस्य बेसिक् शब्दस्य प्रकृतिशब्दस्य स्वरूपं किञ्चित् भिन्नं भवति, परन्तु यदा समासः जायते तदनन्तरं तस्य प्रयोगे कश्चन भेदः भवति। यदा आकारान्तत्वं भवति, यदा दशन् इति नकारान्तशब्दः, दशन् इति नकारान्तशब्दः, परन्तु यदा समासः भवति तर्हि नकारान्तसमासः न भवति, तत्र आकारान्तः भवति, उपदशाः इति। तादृश किञ्चित् वैशिष्ट्यमस्ति। पश्यतु, तस्य पश्यतु, त्रिंशतः समीपे ये सन्ति ते उपत्रिंशाः, तत्र सर्वत्र आकारान्त बहुवचनं। षष्ठी इति इकारान्त अस्ति, तत्र पश्यतु, षष्ठेः समीपे ये सन्ति ते उपषष्ठाः इति आकारान्तः। अशीति इति शब्दः, अशीतेः समीपे ये सन्ति ते उपाशीताः, नवतेः समीपे ये सन्ति ते उपनवताः इति। तत्र संख्या उत्तर बहुव्रीहौ सामान्यतः आकारान्तः भवति, आकारान्त शब्दः भवति अन्ते। समस्तपदस्य
अन्तः आकारान्तशब्दः भवति इति तस्य एकं विवरणं, तत्र विशेषविवरणम् अस्ति। तावदेव तस्मिन् विषये वक्तव्यम् अस्ति। तदनन्तरं वयं दृष्टवन्तः तृतीयं, तत्र तृतीयं किमस्ति, संख्य उभयपदः इति अस्ति। तदपि वयं पश्यामः। संख्य उभयपदः इत्यत्र पश्यतु कानिचन उदाहरणानि। अहं पूर्वम् एकम् उदाहरणं, द्वौ वा त्रयो वा द्वित्राः इति पूर्वम् एकम् उदाहरणं दर्शितवान्। अत्र इतोपि द्वित्राणि उदाहरणानि सन्ति, पश्यतु। अत्र किं किम् अस्ति, यदा अहं परीक्षायां द्वित्राः लेखनीः नयामि इति एकं वाक्यं। तत्र किमस्ति, अत्र वैशिष्ट्यं नाम संख्या उभयपदमस्ति, अर्थात् पदद्वयमपि संख्यावाची, पदद्वयमपि अत्र संख्यावाची अस्ति। तस्मात् संख्या उभयपद इति उच्यते। संख्या उभयपदसमासः इति तस्य द्वे वा तिस्रः वा इति अस्ति। द्वे वा तिस्रः वा द्वित्राः इति प्रयोगः। अत्र लेखनीः इति स्त्रीलिङ्गमस्ति। कक्षायां त्रिचतुराः छात्राः मम सखायः सन्ति। किं, कक्षायां त्रिचतुराः छात्राः मम सखायः सन्ति। त्रिचतुराः छात्राः, त्रयः वा चत्वारः वा इति त्रिचतुराः इति समासः। गृहमिदं पञ्चशेषु मासेषु निर्मितं भविष्यति इति वाक्यं। गृहम् इदं पञ्चशेषु मासेषु निर्मितं भविष्यति। तत्र पञ्चशेषु इति अस्ति, पञ्चशाः इति वस्तुतः समासः। तत्र विशेषणं सप्तमी अस्ति इति कृत्वा अत्रापि पञ्चशेषु इति सप्तमी कृता अस्ति। मूलतः शब्दः पञ्चशाः इति। तर्हि पञ्च वा षड् वा पञ्चशाः। तर्हि एवं द्वित्राणि उदाहरणं, द्वित्राः, यदा अहमेव स्वयम् इदानीम् उक्तवान् द्वित्राणि उदाहरणानि, द्वित्राणि उदाहरणानि इति, द्वित्राणि इति तदेव संख्योभयपदसमासः। त्रिचतुराः, पञ्चशेषु इत्यादि तत्र उदाहरणानि। एतस्य पश्यामः वयम्। एवमेपि नियमः एवमेवमस्ति। पूर्वपदं संख्यावाचकं सुबन्धं भवति, उत्तरपदं संख्यावाचकं सुबन्धं भवति। उदाहरणानि दत्तानि तत्र द्वित्राः, जनाः, छात्राः, वानराः, यत्किमपि। विग्रहवाक्यं द्वौ वा त्रयो वा। तत्र अन्य विभागाः समस्तपदस्य लिङ्गं विशेषानुसारेण भवति इति अस्ति। तत्र पश्यामः एकवारं। एतत् उद्घाटितं भवति वा इति पश्यामि। क्षम्यताम्। संख्योभयपद बहुव्रीहि समासस्य उदाहरणं पश्यामः। द्वित्राः, अत्र द्वौ वा त्रयः वा इति विग्रहवाक्यं। समासः द्वौ त्रयः इति द्वयोः पदयोः मध्ये भवति। द्वयोः समासे जाते विभक्तिलोपे कृते द्वौ इत्यस्य द्वि इति, त्रयः इत्यस्य च त्रि इति अवशेषः। द्वि त्रि इति समस्तपदं सञ्जातम्। अत्र समस्तपदे अन्त्यस्य इकारस्य स्थाने अकारादेशः भवति। द्वित्र, द्वित्र इति समस्तपदं, तत्र द्वि इति पूर्वपदं, त्रि इति उत्तरपदम्। समस्तपदस्य पुल्लिङ्गे प्रथमा विभक्तौ बहुवचने
द्वित्राः इति रूपं भवति। द्वित्राः इति शब्दस्य द्वौ वा त्रयः वा जनाः इत्यर्थः। एवमस्ति। पश्यतु, एवं च स्पष्टमस्ति। तत्र समस्तपदस्य लिङ्गं विशेषानुसारेण भवति, तत् सर्वत्र एवमेव भवति। तत्र विशेषनियमः, अत्र समस्तपदस्य लिङ्गं विशेषानुसारं भवति। यदा द्वित्राः बालकाः, द्वित्राः बालिकाः, द्वित्राणि फलानि, त्रिचतुराः बालकाः, त्रिचतुराः बालिकाः, त्रिचतुराणि फलानि, एवमेव पञ्चशाः, पञ्चशाः, पञ्चशाणि इत्यपि ज्ञातव्यम् इति तस्य एवं प्रयोगः भवति। एतावत्पर्यन्तम् एतावदस्ति तस्य विवरणमस्ति। संख्यौ उभयपतः इति तत्र समासः बहुव्रीहिः। इदानीं चतुर्थः विशेषबहुव्रीहिः अस्ति सः पूर्वपदः। सः पूर्वपदः इति श्रुत्वा एव वयम् अवगन्तुं शक्नुमः। तत्र सः इति पदं तत्र तेन सह स्यात् इत्यर्थः। तत्र पश्यामः वयं किं कानि पूर्वमहम् उक्तवान् शिष्येण सह वर्तते इति। सशिष्यः इति एकम् उदाहरणमहं पूर्वम् उक्तवान्। इदानीम् अपर उदाहरणानि वयं तत्र पश्यामः। महाभारतयुद्धे अर्जुनः सपुत्रः अयुध्यत इति एकं वाक्यं। पश्यतु, सपुत्रः, पुत्रेण सह। महाभारतयुद्धे अर्जुनः सपुत्रः अयुध्यत इति अस्ति। सपुत्रः इति पुत्रेण सह, भवन्तः जानन्ति, यदा अभिमन्यु पुत्रेण सह इति सपुत्रः अथवा सहपुत्रः इति, तद् वैकल्पिकः अस्ति तत्र विषयः। समासे सति तत्र सः इत्यस्य स्थाने यः सकारः भवति सः सकारः वैकल्पिकः अस्ति। इत्युक्ते उभयतापि रूपं भवति। सपुत्रः इत्यपि रूपं भवति, सहपुत्रः इत्यपि रूपं भवति। पितुः आज्ञानुसारं रामः सहभार्यः वनं गतः। पश्यतु, वाक्यं स्पष्टमस्ति। सहभार्यः इति पदं। सहभार्यया इति सभार्यः इत्यपि प्रयोगः अस्ति, सहभार्यः इत्यपि प्रयोगः अस्ति। उभयदापि शुद्धमस्ति। सगौरीकः शम्भुः अस्मासु कृपालुः भवेत् इति अस्ति। सगौरीकः, सगौरीकः इति तत्र एकः कप् प्रत्ययः अपि भवति। सः गौर्या, सः गौर्या, सः पार्वत्या इत्यर्थः। सगौरीकः अथवा सः गौरीकः इति तत्र भवति। एतस्यापि वयं पश्यामः। पश्यतु, सः इति पूर्वपदम्, उत्तरपदं तृतीयान्तं सुबन्तम्। उदाहरणानि सपुत्रः, सहपुत्रः, विग्रहवाक्यं तत्र पुत्रेण सह। अन्ये विशेषाः सः इत्यस्य विकल्पेन स इति आदेशः भवति। कथं प्रक्रिया भवति एतस्य इत्यपि वयं पश्यामः। सः पूर्वपद बहुव्रीहि समासस्य उदाहरणं पश्यामः। सपुत्रः, अत्र सः पुत्रेण इति द्वयोः पदयोः मध्ये समासः भवति। तत्र सः इत्येतत् अव्ययपदम्। पुत्रेण इति शब्दस्य समासे विभक्तिलोपः पुत्र इति अवशेषः। सः पुत्र, सः पुत्र इति समस्तपदं भवति। अत्र समासे कृते सः इति शब्दस्य स्थाने स इति प्रयुज्यते। एवञ्च स पुत्र, सपुत्र इति समस्तपदम्। अत्र स इति पूर्वपदं, पुत्र इति उत्तरपदं, सपुत्र इति समस्तपदं भवति। अस्य प्रथमा विभक्तौ एकवचने पुल्लिङ्गे सपुत्रः इति रूपम्। सपुत्रः इति शब्दस्य पुत्रेण सह विद्यमानः पिता इत्यादयः अर्थाः भवन्ति। एवं प्रयोगः भवति।
पश्यतु सरलतया अवगतम् अस्माभिः तत्र पश्यामः एतस्य सः इति अव्ययस्य तृतीयान्तेन सुबन्तेन सह समासः भवति अन्यपदार्थे इति एतत् महत्त्वपूर्णः नियमः सः इत्यस्य केन तृतीयान्तेन सुबन्तेन सह समासः भवति इति उक्तम् अन्ये शब्दाः तत्र केचन सन्ति पश्यतु शिष्येण सह सशिष्यः कुटुम्बेन सह इति सकुटुम्बः यजमानः रामेण सहितं रागेण सहितं इति सरागं गीतं शरेण सह सशरः क्रोधेन सह सक्रोधः इत्यादि तत्र कानिचन उदाहरणानि अपि दर्शितानि एवं तत्र संख्या सह पूर्वपदः इति तत्र अस्ति इदानीं व्यतिहारलक्षणः इति अस्ति व्यतिहारलक्षणः बहुव्रीहि तत्र अस्ति यदा परस्परं युद्धादिकं कुर्वन्ति तत्र दर्शयामि उदाहरणं दर्शयामि पश्यतु एतानि उदाहरणानि सन्ति तत्र व्यतिहारः राक्षसानां वानरैः सह केशाकेशी युद्धं प्रवृत्तम् यदा परस्परं कलहं युद्धं कुर्वन्ति एकः अपरस्य केशान् गृहीत्वा तत्र युद्धं करोति इति केशाकेशी इति प्रयोगः केशाकेशी कलहसमये भवन्तः तत् द्रष्टुं शक्नुवन्ति एकः अपरस्य केशान् गृह्णाति कदाचित् तत्र कलहसन्दर्भे युद्धं करोति केशेषु गृहीत्वा प्रवृत्तम् इदं युद्धम् इति केशाकेशी युद्धम् इति उच्यते तर्हि एकं तद् अपरं पश्यामः दुर्योधनस्य भीमसेनस्य च मध्ये प्रवृत्तं बाहुबाहवी युद्धं महाभारते वर्णितम् मुष्टियुद्धं बाहौ गृहीत्वा प्रवृत्तम् इदं युद्धम् इति बाहुबाहवी युद्धम् यः प्रवृत्ते दण्डादण्डी युद्धे बहवः योधाः आहताः अत्र शब्दः अस्ति दण्डादण्डी इत्युक्ते दण्डैः प्रहृत्य प्रवृत्तम् इदं युद्धम् इति दण्डादण्डी तदनन्तरं पुनः अस्ति मुसलैः प्रवृत्तं युद्धम् इति अस्ति तत्र पश्यतु श्रीकृष्णे वैकुण्ठं प्राप्सिते वृष्णीनां मुसलामुसलि युद्धं प्रवृत्तं यादवाः परस्परं मुसलामुसलि युद्धं कृत्वा परस्परं मृताः इति अस्ति मुसलैः प्रहृत्य प्रवृत्तम् इदं युद्धं मुसलामुसलि इति अस्ति एवं भीमसेन जरासन्धयोः मध्ये प्रवृत्ते मुष्टि युद्धे जरासन्धः भीमसेनेन हतः अत्रापि एवमेव मुष्टिभिः प्रहृत्य प्रवृत्तम् इदं युद्धम् इति मुष्टि इति प्रयोगः तर्हि एतत् सर्वं किं भवति व्यतिहारलक्षणः बहुव्रीहि इति उच्यते बहूनि उदाहरणानि भवन्तः यदा पठन्ति द्रष्टुं शक्नुवन्ति तत्र पश्यतु अत्र कथम् एतस्य नियमः व्यतिहारलक्षणस्य नियमः एवं टेबल् मध्ये दर्शयति पूर्वपदं तृतीयान्तं सुबन्धं भवति सप्तम्यन्तं सुबन्धं भवितुमर्हति उत्तरपदं तृतीयान्तं सुबन्धम् अथवा सप्तम्यन्तं सुबन्धं भवति उदाहरणानि दण्डादण्डी केशाकेशी दण्डैः प्रहृत्य प्रवृत्तमिदं युद्धं केशेषु गृहीत्वा प्रवृत्तं समस्तपदे प्रहृत्य इति पदं योज्यते समस्तपदे गृहीत्वा इति पदं योज्यते तत्र भिन्नप्रकारेण तत्र योजयितुं सन्दर्भानुसारं तत्र योजयितुं शक्यते प्रक्रियादृष्ट्या एकवारं पश्यामः कथं शब्दानां योगः भवति इति व्यतिहारलक्षण बहुव्रीहेः उदाहरणं पश्यामः दण्डादण्डी दण्डैश्च प्रहृत्य इदं युद्धं प्रवृत्तम् इति दण्डादण्डी यस्मिन् युद्धे जनाः
परस्परं दण्डेन ताडयन्ति तत्र दण्डादण्डी इत्युच्यते। अत्र दण्डैः दण्डैः इति द्वयोः पदयोः मध्ये समासः भवति। समासे जाते उभयोः पदयोः विभक्त्योः लोपे सति प्रातिपदिकरूपं दण्ड इत्येव अवशिष्यते। दण्ड दण्ड। अत्र पूर्वस्य दण्डशब्दस्य यः अन्त्यः अकारः तस्य स्थाने दीर्घः भवति। दण्डादण्ड। अन्ते च अकारस्य स्थाने इकारः भवति। दण्डादण्डी इति शब्दस्य दण्डैः परस्परं प्रहृत्य यत्र युद्धं भवति तत् अर्थः। अत्र एकः विशेषः, व्यतिहारलक्षण बहुव्रीहि समासे समस्तपदम् अव्ययं भवति। एतद् वैशिष्ट्यम् एतस्य। अर्थात् अत्र सर्वे शब्दाः व्यतिहारलक्षणे अव्ययं भवति इति नियमः। तेन कारणेन तत्र विभक्ति इति किमपि न भवति। तत्र दण्डादण्डी इत्येव भवति, केशाकेशी इत्येव भवति। तत्र भिन्नविभक्तिनिर्देशः न भवति इत्यर्थः। तत्र एतत् सर्वं तत्र उक्तमस्ति। एतदेव इदानीं विवृतमत्र। पूर्वपदस्य अन्तिमस्य स्वरस्य स्थाने दीर्घः भवति। यथा दण्ड आ इत्यत्र अकारस्य स्थाने आकारः भवति। दण्ड आ इति भवति, दण्डा इति रूपं भवति। अत्र च समस्तपदम् अव्ययं भवति इति एतानि विशेषनियमः एतस्य। एतद् अवगन्तव्यम् अस्माभिः। तदनन्तरं वयम् इदानीम् अग्रे गच्छामः। अग्रे तस्य एवं भवति। अग्रिमः विषयः महोदय, मम एकः प्रश्नः अस्ति। उकारः अस्ति चेत् तत्रापि दीर्घः भवति किल? बाहु स्वरः भवति चेत् दीर्घः भवति। स्वरः अस्ति खलु, दीर्घः भवति। धन्यवादः। दिगन्तराळलक्षणः इति अस्ति। दिक् विषयः भवति। दिक् भवति खलु, दिग्दिशौ। दिशयोः मध्ये यः भागः भवति तस्य सूचना भवति। तर्हि दिगन्तराळलक्षणः इति तत्र अपरबहुव्रीहि। तत्र पश्यतु, दिगन्तराळ इति द्वयोर्मध्ये अस्य देशस्य दक्षिणपूर्वायां दिशि एकः ग्रामः अस्ति। पश्यतु, अत्र शब्दः अस्ति दक्षिणपूर्वायां। दक्षिणपूर्वायाम् इति प्रयोगः। साउथ ईस्ट। दक्षिणस्याः पूर्वस्याश्च दिशः यदन्तराळम्, अर्थात् द्वयोर्मध्ये दक्षिणदिशा अस्ति, पूर्वदिशा अस्ति, तन्मध्ये यः भागः तदेव अन्तराळं, तदेव दिगन्तराळम् इति उच्यते। दिगन्तराळलक्षणः इति। तत्र पश्यतु, अस्य देशस्य दक्षिणपूर्वायां दिशि एकः ग्रामः अस्ति। दक्षिणपूर्वायां दिशि इत्युक्ते दक्षिणस्याः पूर्वस्याश्च दिशोः यद् अन्तराळम् अस्ति तस्मिन् भागे आग्नेयी दिक् इति उक्तं। दिक् विषयः अस्ति। अत्र सर्वे दिक्वाचकाः भवन्ति। अस्य ग्रामस्य पूर्वोत्तरायां दिशि नदी प्रवहति इति वाक्यं। पूर्वोत्तरायाम् इति उदाहरणं। पूर्वोत्तरायां, पूर्वस्याः उत्तरस्याः च दिशोः यदन्तराळं पूर्वोत्तरा इति, ऐशानी दिक् इत्यर्थः। उत्तरपश्चिमायां दिशि वनम् अस्ति। उत्तरस्याः पश्चिमायाः च दिशोः यदन्तराळं तद् उत्तरपश्चिमा इति, वायवी दिक् इति उच्यते। पश्चिमदक्षिणायां च दिशि महान् पर्वतः अस्ति। पश्चिमायाः दक्षिणस्याः च दिशोः यदन्तराळं तत् किं भवति? पश्चिमदक्षिणा, नैऋती दिक् इति उच्यते। तर्हि एवं तत्र अत्र सर्वत्र दिक् विषयः समासस्य पदद्वयम् उभयमपि तत्र किमस्ति? दिग्वाचकशब्दः। अत्र अर्थः भवति तयोर्दिशोः तयोः मध्ये यत् अन्तराळमस्ति तस्य सूचना भवति। अत्र नियमाः समानाः। पूर्वपदं दिग्वाची सुपन्तं,
उत्तरपदं दिग्वाची सुबन्धम् उदाहरणम् उक्तं दक्षिणस्याः पूर्वस्याश्च एतदस्ति तत्र पश्यामः एतस्यापि कथमिति अधुना दिगन्तराललक्षण बहुव्रीहि समासस्य उदाहरणमेकं पश्यामः दक्षिणस्याश्च पूर्वस्याश्च दिशोः यदन्तरालं सा दक्षिणपूर्वादिक दक्षिणस्याः इति द्विग्वाचकं पदं पूर्वस्याः इत्यपि द्विग्वाचकं पदम् उभयोः पदयोः अन्तराले वाच्ये समासः भवति समासे जाते दक्षिणा पूर्वा इति प्रातिपदिकरूपम् अनयोः अवतिष्ठते ततः दक्षिणा पूर्वा इत्यत्र पूर्वपदभूतस्य दक्षिणाशब्दस्य यः अन्त्यः आकारः तस्य ह्रस्वो भविष्यति दक्षिणपूर्वा इति एवम् अत्र दक्षिणपूर्वा इति समस्तं पदं दक्षिण इति पूर्वं पदं पूर्वा इति च उत्तरपदं भवति प्रथमा विभक्तौ एकवचने दक्षिणपूर्वा इत्येव रूपं भवति अस्य शब्दस्य दक्षिणस्याः दिशः पूर्वस्याश्च दिशः यः मध्यभागः सः अर्थः पश्यतु तत्र तत्र एतद् चित्रेण तत् स्पष्टं कृतं दिग्वाचिनोः सुबन्धयोः मध्ये समासो भवति यदि अन्तराळम् अन्यपदार्थः भवति द्वयोः दिशोः मध्यादिक् अन्तराळम् इति कथ्यते इति एतावत् एतस्य विवरणम् अस्ति तदेव दिगन्तराळलक्षणः विशेषबहुव्रीहिः इदानीम् अग्रिमे पश्यामः नञर्थबहुव्रीहिः इति अस्ति नञर्थबहुव्रीहिः श्रुत्वा एव वयम् अवगन्तुं शक्नुमः तत्र नै इति विषयः भवति अविद्यमानत्वं तत्र पश्यतु उदाहरणं पश्यतु लोके अस्मिन् अथनोपि पुरुषः विद्यावान् भवति लोके अस्मिन् अथनोपि पुरुषः विद्यावान् भवति अधनः इति शब्दः अधनः अधनः इत्युक्ते अविद्यमानं धनं यस्य सः इति अधनः इति तत्र नै समासः नै बहुव्रीहि समासः तत्पुरुषे भी अस्ति नै तत्पुरुषः अस्ति एव न सत्यम् असत्यम् इत्यादिकं परन्तु अत्र अन्यपदार्थः अस्ति अस्य विषये वैशिष्ट्यं नाम अत्र अन्यपदार्थप्रधानः अस्ति अविद्यमानं धनं धनम् अत्र विषयः नास्ति धनं यस्य हस्ते नास्ति सः अत्र अर्थः यस्य हस्ते नास्ति सः अत्र सूचकः अस्ति न तु धनं न धनम् इति अधनमेव भवति परन्तु अत्र तथा नास्ति अविद्यमानं धनं यस्य सः इति अधनः अदोषामतिः नरस्य कार्यसिद्ध्यै कल्पते अविद्यमानाः दोषाः यस्याः सा अदोषा इति अदोषामति मति इति स्त्रीलिङ्गमस्ति इति कृत्वा अदोषा इति पुनः महाराजः पाण्डुः अपुत्रीकः आसीत् अपुत्रीकः इत्युक्ते अविद्यमाना पुत्री यस्य सः इति अपुत्रीकः महत् अपि सरः अजलं न शोभते तत्र पश्यतु अजलम् इत्यस्य अविद्यमानं जलं यस्मिन् तत् अजलम् इति प्रयोगः भवति तर्हि एतस्यापि एवं प्रक्रिया भवति यदा वैशिष्ट्यं पश्यामः पूर्वपदं नै भवति निषेधार्थक अव्ययम् उत्तरपदं समर्थं यं कमपि सुबन्धं भवितुमर्हति उदाहरणानि दत्तानि यदि उत्तरपदं हलाति तर्हि पूर्वपदं अ इति प्रयुज्यते यदि अजाति तर्हि अन् इति प्रयुज्यते यदा वयं जानीमः तद् वयं कर्मधारय समासेपि वयं दृष्टवन्तः तत्रापि मया प्रतिपादितमस्ति तद् कारणं तत्र स्वरः अस्ति चेत् यदा वयं जानीमः तत्र अन इति भवति अनपत्य इति अस्ति किल महोदय अनपत्यम् इति भवति सत्यं नञ् बहुव्रीहेः एकम् उदाहरणं पश्यामः
एतस्मिन् वृक्षे फलानि सन्ति। एतस्मिन् फलानि न सन्ति। यस्मिन् वृक्षे फलानि न सन्ति सः अफलः वृक्षः। अत्र न फलानि इति द्वयोः पदयोः मध्ये समासः भवति। अत्र न इति अव्ययम्, फलानि इति फलशब्दस्य प्रथमा विभक्तौ बहुवचने रूपम्। एतयोः द्वयोः पदयोः मध्ये समासः भवति। समासे न इति शब्दस्य स्थाने अ इति प्रयुज्यते। अफल, अफल एषः बहुव्रीहि समासः। अत्र अन्यपदार्थः प्रधानं भवति। प्रकृते च उदाहरणे यस्मिन् वृक्षे फलानि न सन्ति सः वृक्षः अन्यपदार्थः। अफल इति समस्तपदस्य सः वृक्षः एव अर्थः। अत्र अ इति पूर्वपदं, फल इति उत्तरपदं, अफल इति समस्तपदं, वृक्षः अन्यपदार्थः। अफल इति समस्तपदस्य प्रथमा विभक्तौ एकवचने अफलः इति रूपं भवति। स्पष्टं जातम् इति भावयामि। एवमस्ति, अविद्यमानम् इति सुबन्धस्य समर्थेन सुबन्धेन सह समासः भवति इति एतद् अस्माभिः इदानीं विवृतम्। अन्यानि कानिचन उदाहरणानि। अविद्यमानः पुत्रः यस्य सः अपुत्रः भीष्मः इति तत्र। अविद्यमानः नाथः यस्य सः इति अनाथः। न विद्यते व्ययं यस्य तत् इति अव्ययम्। तस्य अन्यपदार्थं दर्शयितुं तत्र एकं ब्राकेट् मध्ये शब्दः दत्तः। अविद्यमानः अन्तः यस्य सः अनन्तः। न विद्यते परिग्रहः यस्य सः अपरिग्रहः, एतत् पत्नी नास्ति इति ब्रह्मचारी इत्यर्थः। तर्हि एवं कानिचन अन्यानि उदाहरणानि अस्य दत्तानि सन्ति। इदानीं वयम् अग्रे गच्छामः। अस्मिन् प्रकरणे अग्रिममस्ति प्रातिबहुव्रीहि इति अस्ति। प्र इत्यादि शब्दाः तत्र भवन्ति। तत्र पश्यतु, अव्ययशब्दाः भवन्ति। तत्र प्र इत्यादि तत्र भवन्ति। दुर्बुद्धिः, अनन्तरं तत्र एवमस्ति, एतस्य किञ्चित् एकं वैशिष्ट्यं वक्तव्यमस्ति। नैबहुव्रीहि, प्रातिबहुव्रीहि, अनन्तरम् उपमानपूर्वपदबहुव्रीहि इति इदानीं तृतीय अग्रिम अन्तिमम्। एते सर्वे वस्तुतः समानाधिकरणबहुव्रीहौ एव अन्तर्भवति। समानाधिकरणबहुव्रीहौ एव अन्तर्भवति। परन्तु किञ्चित् विशिष्टसमासः अस्ति। एतद् व्याख्याने तत्र तत्तत् नाम्ना व्यवह्रियते इति कृत्वा तत् ज्ञापयितुम् अत्र विशेषे योजिताः सन्ति। वस्तुतः एते व्यधिकरणबहुव्रीहि इति नास्ति, समानाधिकरणबहुव्रीहिरेव अस्ति। परन्तु तत्र किमस्ति, तत्तन्नाम्ना एतस्य प्रसिद्धिः। यदा नै इति अस्ति इति कृत्वा नै बहुव्रीहि, प्र इत्यादि प्रयोगः भवति इति कृत्वा प्रातिबहुव्रीहि, अनन्तरम् उपमानं पूर्वपदमस्ति इति कृत्वा उपमानपूर्वपद इति व्यवहारः इति तस्य वैशिष्ट्यं। तेन कारणेन एतस्य योगः अत्र, अन्यत् किमपि नास्ति तत्र। पश्यतु, अत्र दुर्बुद्धिः पुरुषः। दुर्बुद्धिः पुरुषः सर्वत्र दुःखम् अवाप्नोति इति वाक्यं। दुर्बुद्धिः, तत्र दुर् इति अव्ययम्। दुर् इति तत्र निपातः, तेन सह तत्र एतद् भवति। दुर्गता बुद्धि यस्य सः इति दुर्बुद्धि। सर्वतः धूमेन आवृतः प्रदेशः निर्मशकः भवति। निर्गताः मशकाः यस्मात् सः इति निर्मशकः। पश्यतु, अत्र एतस्य वैशिष्ट्यमस्ति, एतत् सर्वं समानाधिकरणबहुव्रीहि अस्ति।
निर्गताः मशकाः यस्मात् सः इति निर्मशकः। वनं प्रस्थितं रामं तस्य सुमतिः भार्या सीता अन्वगच्छत्। सुमतिः इति प्रयोगः। शोभना मतिः यस्याः, शोभना मतिः यस्याः सा इति सुमति। निर्जने वनप्रदेशे सर्वैः वासः कर्तुं न शक्यते। निर्जन निर्गताः जनाः यस्मात् इति सः निर्जनः। दुर्नीतिना दुर्योधनेन पांडवाः द्यूते पराजिताः। दुर्नीति इति शब्दः। दुर्गता नीतिः यस्य सः इति दुर्नीतिः इति प्रयोगः। एवमेव एतस्य उदाहरणानां तत्र टेबल दत्तमस्ति। एकम् उदाहरणं दृष्ट्वा अग्रे गच्छामः। प्रादिबहुव्रीहेः उदाहरणं पश्यामः। निर्धन निर्गतं धनं यस्मात् सः निर्धनः। अत्र निर्गतं धनम् इति द्वयोः पदयोः मध्ये समासः भवति। समासे करणीये निर्गत इति शब्दस्य स्थाने निर् इति शब्दस्य प्रयोगः भवति। निर्धनम् अत्र समासे जाते धन शब्दस्य विभक्तिलोपे संजाते धन इति अपशिष्यते। निर्धन निर्धन इति प्रातिपदिकम्। अत्र निर् इति पूर्वपदं, धन इति उत्तरपदम्, निर्धन इति च समस्तपदं भवति। अयं बहुव्रीहिसमासः। अत्र अन्यपदार्थः प्रधानं भवेत्। अत्र च यस्मात् पुरुषात् धनं निर्गतं सः पुरुषः अन्यपदार्थः। निर्धन शब्दस्य च सः पुरुषः एव अर्थः। अस्य प्रथमा विभक्तौ एकवचने निर्धनः इति रूपं भवति। एतस्यापि कानिचन एतत् सर्वम् उक्तमस्ति। इदानीम् एषोऽपि समासः समानाधिकरणानां सुबन्धानां मध्ये एव भवति, तदुक्तं मया। किन्तु अत्र समस्तपदे पूर्वपदानां तत्र किं भवति इति उक्तं। पूर्वपदानां दुर्गत निर्गत शोभन इति शब्दानां स्थाने तत्र एतदुक्तं दुर् निर सु इति एते शब्दाः प्रयुज्यन्ते। अतः एषः अपि समानाधिकरण बहुव्रीहेः भेदः एव, न तु अन्योयं समासः इति भ्रमितव्यम् इति तत्र किञ्चित् ईषत् विवरणं दत्तम्। एतत् भवद्भिः अवगतं स्यात् एतस्य स्वरूपविषये इति अहं भावयामि। कानिचन उदाहरणानि। शोभनं कृतम् इति सुकृतं, सुकृतम् अध्यापनम् अथवा सुकृतं कार्यम् इत्यादि उदाहरणानि। शोभना मेधा यस्य सः सुमेधाः। दुर्गता गतिः यस्य सः दुर्गतिः तत्र हरिश्चन्द्रः। दुर्गता मेधा यस्य सः दुर्मेधाः। निर्गता करुणा यस्मात् सः निष्करुणः व्याधः। निर्गतः अर्थः यस्मात् तत् निरर्थकम् इति शब्दाः परिचिताः, सुपरिचिताः शब्दाः एते। केवलं प्रयोगार्थम् एतत् अस्माभिः। एतस्मिन् प्रकरणे वयम् इदानीम् अन्तिमं पश्यामः। अत्रापि एवमेवमस्ति। एतदपि समानाधिकरणमेव अस्ति, परन्तु विशेषतः तस्य विशेषप्रयोगः अस्ति इति कृत्वा विशेष तत्र उक्तमस्ति। भवन्तः जानन्ति एतदपि यदा वयं प्रयोगे तु वयं बहुवारं दृष्टवन्तः। पश्यतु, देवालये उष्ट्रमुखः पुरुषः मया दृष्टः। किमस्ति, कथमस्ति तस्य? उष्ट्रमुखम् इव मुखं यस्य सः उष्ट्रमुखः। उष्ट्रस्य मुखमिव मुखम्। अद्यतन कार्यक्रमे
जलजाक्षी नर्तिष्यति। जलजाक्षी इति शब्दः जलजे कमले जलजे इव अक्षिणी यस्याः सा जलजाक्षी। हंसगमना दमयन्ती राजहंसं दृष्ट्वा चकिता। तर्हि हंसगमना इति अस्ति। हंसस्य गमनम् इव गमनं यस्याः सा इति हंसगमना इति प्रयोगः। एवम् अन्यानि उदाहरणानि अस्माभिः द्रष्टव्यानि सन्ति। तत्र एवमस्ति, यदा प्रसिद्धम् उदाहरणमस्ति गजाननः। गजाननः इति प्रसिद्धम् उदाहरणं। यदा गजस्य गजाननम् इव आननं यस्य सः इति गजाननः इति प्रयोगः भवति। तत्रापि एवमेवम् अस्माभिः द्रष्टव्यम् इत्यर्थः। यदा उपमावाची सुबर्थं सुबन्धं पश्यामः, एतस्य प्रक्रिया मध्ये कथं भवति इत्यपि पश्यामः। नास्ति इति मन्ये, दत्तं नास्ति। एषः समासः उपमानवाचकपदस्य उपमेयवाचकस्य च पदस्य मध्ये भवति। परम् अस्मिन् समासे यः विग्रहः प्रदर्श्यते तत्र पूर्वपदं क्वचित् समस्तपदम् अस्ति। तदेव गजाननम् इव आननं यस्य सः इति अस्ति खलु। तस्मिन् समस्तपदे यद् उत्तरपदं तस्य लोपश्च भवति। यथा उष्ट्रमुखमिव मुखं यस्य सः इत्यत्र उष्ट्रमुख इति पूर्वपदं समस्तं, तत्र यत् मुखम् इति उत्तरपदं तस्य लोपः भवति इति उक्तं। तत्र तावदेव तस्य विवरणमस्ति। अन्य केचन शब्दाः तत्र दत्ताः सन्ति। पश्यतु, हंसगमनमिव गमनं यस्य सः इति हंसगमनः। पुनः किमस्ति तत्र गजाननम् इव आननं यस्य सः गजाननः। कुण्डम् इव ऊधः यस्याः सा कुण्डोध्नी। गौ विषये वदति। पुण्डरीके इव अक्षिणी यस्य सः पुण्डरीकाक्षः। पुण्डरीके इव अक्षिणी यस्य सः पुण्डरीकाक्षः इति तत्र अस्ति। एतावत् एतस्य विवरणम् अस्ति। तदनन्तरं वयम् अत्र गच्छामः। एतावत्पर्यन्तं तस्य विवरणं दृष्ट्वा यदा एतदस्ति, एतदेव तत् टेबल् अहं प्रथमवारं पूर्वं दर्शितवान्। एतस्य पूर्णविवरणम् इदानीं जातम्। अर्थात् व्यधिकरण बहुव्रीः इति विषये अस्माकं पूर्वं विवरणं जातं। तदनन्तरम् अत्र पश्यतु, तत्र एतद् मया प्रतिपादितं। तत्र किमस्ति, नै बहुव्रीहिः प्रातिबहु, एतद् भवतां पुस्तकेपि अस्ति। नै बहुव्रीहिः प्रातिबहुव्रीहिः उपमानपूर्वपदबहुव्रीहिश्च समानाधिकरणम् इत्यत्र समानाधिकरणम् इत्यत्रैव अन्तर्भवति। समानाधिकरणबहुव्रीहौ एव अन्तर्भवति इति उक्तं। तत्र तत्तन्नाम्ना व्याख्यानादिषु व्यवह्रियते इति ज्ञापनार्थं केवलं विशेषे योजिताः इत्यपि उक्तम्। एतावत् तस्य विवरणम् अस्ति। तत्र इदानीम् अग्रिमः विषयः अस्ति अस्माकं। किं भवति, अग्रिमविषयः अस्ति द्वन्द्वसमासविषये अस्माभिः इदानीं चर्चा करणीया अस्ति। द्वन्द्वसमासविषये, द्वन्द्वसमासः तस्मिन् विषये वयम् इदानीम् अत्र वयं तिष्ठामः। अग्रिमे शनिवासरे वयं द्वन्द्वसमासविषये पुनः चर्चां कुर्मः। शान्तिमन्त्रेण समापयामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति। गुरुभ्यो नमः। सर्वेषां शुभरात्रिः।